श्रीशुक उवाच व्यवसितो बुद्ध्या समाधाय मनोहृदि जजापपपरमञ्जाप्यम् प्राग्जन्मन्यनुशिक्षितम् गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत एतच्चिदात्मकम् पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयम् योऽस्मात्परस्माच्च परं स्तम् प्रपद्ये स्वयंभुवम् यस्वात्मनीदम् निजमाय यार्पितम् क्वचिद्विभातम् तत्तिरोहितम् अविद्धदृक्साक्षुभयम् तदीक्षते स आत्ममूलोऽवतु माम् न पञ्चत्वमितेषु कृत्स्नसु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीद्गहनङ्गभीरञ् यस्तस्य पारेऽभि विराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हन्ति गन्तुमीरितुम् यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गामुनयः सुसाधवः चरन्त्यलोकव्रतमव्रणं वने भूतात्मभूतास्सुरदः समे गतिः न विद्यते यस्य च जन्मकर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय स्वमाययातान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्वेन प्रतिलभ्याय नैष्कर्मेण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमःताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये मुला नमः सर्वेन्द्रियगुणदृष्टे सर्वप्रत्ययहेतवे असताच्छाययोक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारणिच्छन्नचिदूष्मपाय तत्क्षोभविस्फूर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयम्प्रकाशाय नमस्करोमि मादृप्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरिकरुणाय न मूलयाय स्वांशेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु सक्तैर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नमईश्वराय यन्धर्मकामार्थविमुक्तिकाम भजन्त इष्टाङ्गतिमाप्नुवन्ति किम् त्वा देहमव्ययम् करोतु मेदभृदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नाः तमक्षरं ब्रह्मपरं परेश अतीन्द्रियं सूक्ष्ममिवातिदूर मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदालोकाश्चराचराः नामरूपविभेदेन फल्ग्व्याचक्वलया कृताः यथार्चिषोऽग्नेः सवितुर्गभस्तयो निर्यान्ति संयात्य सकृत्स्वरोचिषः तथा यं गुणसम्प्रवाहो बुद्धिर्मनःखानिशरीरसर्गाः स वै न देवा सुरमर्त्यतिरियं न स्त्री न षण्डो न पुमान्नजन्तुः नायङ्गुणः कर्मनसन्न चासन् निषेधशेषो जयतादशेषः किजीविषेनाहमिहामुयाकि मन्तर्बहिश्चावृतये भयोन्या इच्छामि कालेन न यस्य विप्लवस्तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वसृजं विश्वमविश्वं विश्ववेदसं विश्वात्मा नमजम् ब्रह्म प्रणतोऽस्मि परम्पदम् योगरन्ध्रतकर्माणो हृदि योगविभाविते योगिनोऽयम् प्रपश्यन्ति योगे शन्तन्नतोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधीगुणाय अखिलधीगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणामनवाप्यवर्त्मने नायं वेद स्वमात्मानै यच्छक्त्या हन्धिया हतं तन्दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषम् ब्रह्मादयो विविधलिङ्गभिदाभिमानाः नैते यदोपसश्रुकुर्निखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत् तन् तद्वदार्तमुपलभ्य जगन्निवासस्तोत्रन्निशम्य दिविजैः सह संस्तुवद्भिः छन्दोमयेन गरुडेन समूह्यमान चक्रायुधोऽभ्यगमदाशुयतो गजेन्द्रः सोऽन्तः सरस्युरुबलेन गृहीत आर्तो दृष्ट्वा गरुत्मतिहरिङ्ख उपात्तचक्रम् उत्क्षिप्य साम्बुजकरं गिरमाहकृच्छ्रान्नारायणाखिलगुरो भगवन् नमस्ते तं वीक्षपीडितमजः सहसावतीर्य सग्राहमाशु सरसः कृपयोजहार ग्राहाद्विपाटितमुखादरिणागजेन्द्रं सम्पश्यतां मुचदुस्त्रियाणां श्रीकृष्णार्पणमस्तु